एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम नमो भगवते श्री महागणाधिपतये नमो नमः। सायं करपूर्णाग्नि दिव्य परिमला सुगन्धविदा धूपमाग्राभिधानि वनस्पत्युर्भूतो तन्नो देवानां गोपोऽहं प्रतिगुष्यता। दिव्य परिमला सुगन्धभरिता धूपमाग्राभिधानि। ओम नमो भगवते वासुदेवाय नमो नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो महालक्ष्मी प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ओम नमो भगवते श्री महालक्ष्मी देवताभ्यो नमः। गणाधिपति देवताभ्यो नमो नमः। ओम नमो भगवते वासुदेवाय नमो नमः। ओम श्री गोविंद गोविंद गोविंद। ओम शंभोर्हग्नेय प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीय प्राते श्री श्वेतावरहकल्पे वैवस्वता मन्वन्तरे कलियुगे प्रथम भागे जम्बोद्वीपे भरतवर्षे भरतखण्डे नन्दाकारिण्या गोदावर्या दक्षिणे तीरे शालिवाहन ऋगे बौद्धवतारे शिवक्षेत्रे अस्मिन् वर्तमाने व्यवहारिके चन्द्रमानेन प्रभावादे षष्ठी संवत्सराणां श्रीमतो श्रीमङ्गलकरा विश्वावसु संवत्सर दक्षिणायन हेमन्त ऋतौ पुष्यमासः कृष्णपक्षया तृतीयादितिम्यानां वासरः वासरस्थो भौमवासरयुक्ताय आश्लेष नक्षत्रे प्रीतियोग रुद्रगणदिने विशेष संकष्ट चतुर्थी चंद्रोदय श्री महागणाधिपते देवताभ्यो नमो नमः। फलपञ्चामृताभिषेक पूजाञ्च करिष्ये इति संकल्प्य ओम नमो भगवते श्री महागणाधिपतिम् आवाहयामि। ओम भूः महागणपतिम् आवाहयामि। ओम भुवः महागणपतिम् आवाहयामि स्थापयामि पूजयामि। ओम नमो भगवते श्री महागणाधिपतये नमो नमः। ओम गंगे जलयमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् कुरु। हापो विश्रम योगवः स्थानं भवते ददातनः महेरणाय चक्षुषे यो शिवसंयोगतः तस्य वादीयते जनः औषधीधर्मातरः तस्माहरङ्गं हामवोः यक्षस्य वा जीवतः हापो जनेता जनः। श्रीमहागणाधिपते नमो नमः। ओम गंगे जलयमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् कुरु। शुद्ध जलस्नानानि समर्पयामि। जलस्नानानन्तरं क्षीरस्नानं च करिष्ये। ओम गणाधिपतये नमो नमः। ओम भाव्याय समेते विश्वदत्तो भवावाद्यस्मैवते क्षीरेण स्नापयामि। ओम भाव्याय समेते विश्वदत्तो भवावाद्यस्तु संगते क्षीरेण स्नापयामि।
హలో హలో శుద్ధ జలస్నానాన్ని సమర్పయామి జలస్నానానంతరా ఫలోదక స్నానాన్ని కరిష్యే ఓం హేకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్ ఓం నమో భగవతే వాసుదేవాయ శ్రీ మహాగణాధిపతయే నమో నమః ఓం తస్యంహారుణీమహే घातुं यज्ञाय घातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेषजन् शन्नोऽस्तद्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सगोमिन् हिश्वतो हृत्वा हत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यश्च भव्यम् उतामृतश्च शेषानः यदन्नेन जिरोहते एतावानस्य महिमा अतोऽध्यायागश्च पूरुषः पादो विश्वभूतानि त्रिपादस्यामृतं दिवे फलोदकस्नानानि समर्पयामि फलोदकस्नानानन्तरा आज्यस्नानानि च करिष्ये ॐ नमो भगवते श्रीमहागणाधिपतये नमो नमः ॐ दश्चम्योरारुणीमहे घातुं यज्ञाय घातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेषजन् शन्नोऽस्तद्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद शगोमिन् हिश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यश्च भव्यम् उतामृतश्व शेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागश्च पूरुषः पादो विश्वभूतानि त्रिपादस्यामृतं दिवि ॐ नमो भगवते श्रीमहा गणाधिपतये नमो नमः फलो मधुस्नानानि समर्पयामि मधुस्नानानन्तरा शर्करस्नानानि च करिष्ये ॐ नमो भगवते श्रीमहा गणाधिपतये नमो नमः शर्करस्नानानि समर्पयामि शर्करस्नानानन्तरा कदलीफल ताम्बूल नैवेद्य पूजां च करिष्ये ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ अमृतमस्तु ॐ भोगेकसंहायुक्तं नागवल्लीगदेरुतं कर्पूरं दूढसंयुक्तं ताम्बूलं यो प्रतिगुह्यता देवस्सत्त्वा सवितप्रदये अश्विनोः भावुभ्याः ओष्णास्ताभ्यः श्रीमहागणाधिपतये नमो नमः हरिद्रचूर्णानि समर्पयामि गन्धद्वारां दुरादर्श
नित्यपुष्पाङ्करेषिणीः ईश्वरीगं सर्वभूतानां धाम्योपह्वयेष्यम् कुङ्कुमचूर्णानि समर्पयामि कुङ्कुमचूर्णानन्तरम् अक्षतरोहणं समर्पयामि ओम नमो भगवते श्रीमहागणाधिपतये नमो नमः गन्धद्वारां दुरादर्श नित्यपुष्टाङ्करेषिणीः ईश्वरीगं सर्वभूतानां धाम्योपह्वयेष्यम् दिव्यपरिमळगन्धोदक चूर्णानि समर्पयामि नैवेद्यपूजां च करिष्ये ओम भूर्भुवस्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् दिव्यपरिमळ सुगन्धभरिता धूपमाग्रापयामि ओम हेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् दिव्यपरिमळ सुगन्धभरिता धूपमाग्रापयामि ओम हिरण्यवर्णां हिरणी सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मी ध्यातवेदो महावः तां महावः जातवेदो लक्ष्मीमणपघामिनीः यस्यां हिरण्यमिन्द्रेयं गामश्चं पुरुषानः दिव्यपरिमळा सुगन्धभरिता धूपमाग्रापयामि दोपानन्तरम् आनन्दमया कर्पूरमङ्गलनिराञ्जनां च करिष्ये ॐ हुदाकरातमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकं हनायकैकनायकं विनाशिदेवदैत्यकं नताशुपाशुनाशकं नमामि तं विनायकम् न तेतरातिवेकरं न वोदितार्कभास्वरं नमस्तुरारिभिर्जरं नतादिकापदुर्धरं सुरेश्वरं धिदेश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं कृपाकरं क्षमाकरं मुदाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृता मनस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्दनोक्तिभाजनं सुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनादभीषणं धनञ्जयादिभूषणं कपोलनादवारणं भजे पुराणभारणं नितान्तकान्तधन्तकान्तमन्तकान्तकात्मदं हदिन्त्यरूपमन्तहीन मन्तराय कुन्तरं बृहदन्तरे निरन्तरं वसन्तमेव योगिनां प्रजल्पति प्रभातके रुदिश्वरं गणेश्वरम् महागणेशरष्टभूतिमभ्युपैति सूचिरात्मदेव नामनन्ततं विचिन्तयामि सन्ततम् ओम नमो भगवते श्रीमहागणाधिपतये नमो नमः
ओम हरिद्रोदक स्नानांच करिष्ये गंधद्वारांगरादर्श नित्यपुष्टांकरेषिणीः ईश्वरीयं सर्वभूतानां तहान्योपपयेष्यं गंधद्वारांगरादर्श नित्यपुष्टांकरेषिणीः ईश्वरीयं सर्वभूतानां तहान्योपपयेष्यं हरिद्रोदक स्नानानन्तरं कुंकुमोदक स्नानांच करिष्ये ओम नमो भगवते श्री महागणाधिपतये नमो नमः कुंकुमोदक स्नानांच करिष्ये ओम हेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो धन्ति प्रचोदयात् कुंकुमोदक स्नानानन्तरं गंधो एळ्ळि पेट्टुकोंडि ಬೆಲ್ಲ ಎಳ್ಳಿ गंधोदक स्नानांच करिष्ये गंधद्वारांगुरादर्श नित्यपुष्टांकरेषिणीः ईश्वरीयं सर्वभूतानां तहान्योपपयेष्यं अतः गंधोदक स्नानान् समर्पयामि गंधोदक स्नानानन्तरं फलनीय स्नानांच करिष्ये ओम नमो भगवते श्री महागणाधिपतये नमो नमः हरि ओम ओम हिकटोत्कट सुंदर दंति मुखं भुजगेन्द्र सुसर्पगदाभरणं गजनील गजेन्द्र गणाधिपतिं प्रणतोऽस्मि विनायकहस्तिमुखम् सुर सुर गणपति सुंदर केशं ऋषि ऋषि गणपति यज्ञसमानं भव भव गणपति पद्म शरीरं जय जय गणपति दिव्य नमस्ते गजमुख वक्त्रं गिरिजा पुत्रं घनगुण मित्रं गणपतिमिष प्रियं करधृत परुषं कंकणपाणिं कबलित पद्मरुचिं सुरपति भंजं सुंदर भक्त्रं सुरमणि मणिमुकुटं नयनत्रयवरं नागविभूषित नाना गणपतितं तत्तन्नयनत्रयवर नागविभूषित नाना गणपतितं तत्तन्नाना गणपतितं ओम नमो भगवते श्री महागणाधिपतये नमो नमः फलपञ्चामृत पूजानि समर्पयामि अतः अलंकारासनं देवेश अंगे कृतयानि ते अलंकारासनत्त करुणवेन्दं हरि ओम